माँ चंद्रघंटा देवी स्तोत्र। ध्यान वंदे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढादशभुजां चन्द्रघण्टाय यशस्विनीं कञ्चनाभां मणिपुर स्थितां तृतीयं दुर्गा त्रिनेत्रां खड्गगदा त्रिशूल चापशंर पद्मकमण्डलुमालावराभीतकरां पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवन्दना विवाधारा कान्तकपोलां तुग्गकूचां कमनीयां लावण्यां क्षीणकटिं नितम्बनीं स्तोत्र आपदद्धद्दयि त्वमहि आधाशक्तिः शुभापराम् अनिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहं चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहं नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्य आरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहं ध्यान वंदे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढादशभुजां चन्द्रघण्टाय यशस्विनीं कञ्चनाभां मणिपुर स्थितां तृतीयं दुर्गा त्रिनेत्रां खड्गगदा त्रिशूल चापशंर पद्मकमण्डलुमालावराभीतकरां पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवन्दना विवाधारा कान्तकपोलां तुग्गकूचां कमनीयां लावण्यां क्षीणकटिं नितम्बनीं स्तोत्र आपदद्धद्दयि त्वमहि आधाशक्तिः शुभापराम् अनिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहं चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहं नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्य आरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहं ध्यान वंदे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढादशभुजां चन्द्रघण्टाय यशस्विनीं कञ्चनाभां मणिपुर स्थितां तृतीयं दुर्गा त्रिनेत्रां खड्गगदा त्रिशूल चापशंर पद्मकमण्डलुमालावराभीतकरां पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवन्दना विवाधारा कान्तकपोलां तुग्गकूचां कमनीयां लावण्यां क्षीणकटिं नितम्बनीं स्तोत्र आपदद्धद्दयि त्वमहि आधाशक्तिः शुभापराम् अनिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहं चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहं नानारूपधारिणी
इच्छामयी ऐश्वर्यदायिनीं सौभाग्य आरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। ध्यान वन्दे वाञ्छितलाभाय चन्द्र अर्धकृतशेखरां सिंहारूढादशभुजां चन्द्रघण्टा यशस्विनीं कञ्चनाभां मणिपुर स्थितां तृतीयं दुर्गा त्रिनेत्रां खड्गगदा त्रिशूल चापशंर पद्मकमण्डलुमालावराभीतकरां पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवन्दना विवाधारा कान्तकपोलां तुग्गकूचां कमनीयां लावण्यां क्षीणकटिं नितम्बनीं स्तोत्र आपदद्धद्दयी त्वमहि आधाशक्तिः शुभापराम् अनिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्य आरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। ध्यान वन्दे वाञ्छितलाभाय चन्द्र अर्धकृतशेखरां सिंहारूढादशभुजां चन्द्रघण्टा यशस्विनीं कञ्चनाभां मणिपुर स्थितां तृतीयं दुर्गा त्रिनेत्रां खड्गगदा त्रिशूल चापशंर पद्मकमण्डलुमालावराभीतकरां पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवन्दना विवाधारा कान्तकपोलां तुग्गकूचां कमनीयां लावण्यां क्षीणकटिं नितम्बनीं स्तोत्र आपदद्धद्दयी त्वमहि आधाशक्तिः शुभापराम् अनिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्य आरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। ध्यान वन्दे वाञ्छितलाभाय चन्द्र अर्धकृतशेखरां सिंहारूढादशभुजां चन्द्रघण्टा यशस्विनीं कञ्चनाभां मणिपुर स्थितां तृतीयं दुर्गा त्रिनेत्रां खड्गगदा त्रिशूल चापशंर पद्मकमण्डलुमालावराभीतकरां पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवन्दना विवाधारा कान्तकपोलां तुग्गकूचां कमनीयां लावण्यां क्षीणकटिं नितम्बनीं स्तोत्र आपदद्धद्दयी त्वमहि आधाशक्तिः शुभापराम् अनिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम्। चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री
चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्य आरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् ध्यान वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढादशभुजां चन्द्रघण्टाय यशस्विनीं कञ्चनाभां मणिपुर स्थितां तृतीयं दुर्गा त्रिनेत्रां खड्गगदा त्रिशूल चापशंर पद्मकमण्डलुमालावराभीतकरां पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवन्दना विवाधारा कान्तकपोलां तुग्गकूचां कमनीयां लावण्यां क्षीणकटिं नितम्बनीं स्तोत्र आपदद्धद्दयि त्वमहि आधाशक्तिः शुभापराम् अनिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्य आरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् ध्यान वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढादशभुजां चन्द्रघण्टाय यशस्विनीं कञ्चनाभां मणिपुर स्थितां तृतीयं दुर्गा त्रिनेत्रां खड्गगदा त्रिशूल चापशंर पद्मकमण्डलुमालावराभीतकरां पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवन्दना विवाधारा कान्तकपोलां तुग्गकूचां कमनीयां लावण्यां क्षीणकटिं नितम्बनीं स्तोत्र आपदद्धद्दयि त्वमहि आधाशक्तिः शुभापराम् अनिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम् नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्य आरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् ध्यान वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढादशभुजां चन्द्रघण्टाय यशस्विनीं कञ्चनाभां मणिपुर स्थितां तृतीयं दुर्गा त्रिनेत्रां खड्गगदा त्रिशूल चापशंर पद्मकमण्डलुमालावराभीतकरां पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवन्दना विवाधारा कान्तकपोलां तुग्गकूचां कमनीयां लावण्यां क्षीणकटिं नितम्बनीं स्तोत्र आपदद्धद्दयि त्वमहि आधाशक्तिः शुभापराम् अनिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्री
इष्टमन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहं नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्य आरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् ध्यान वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढादशभुजां चन्द्रघण्टाय यशस्विनीं कञ्चनाभां मणिपुर स्थितां तृतीयं दुर्गा त्रिनेत्रां खड्गगदा त्रिशूल चापशंर पद्मकमण्डलुमालावराभीतकरां पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवन्दना विवाधारा कान्तकपोलां तुग्गकूचां कमनीयां लावण्यां क्षीणकटिं नितम्बनीं स्तोत्र आपदद्धद्दयी त्वमही आधाशक्तिः शुभापराम् अनिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहं चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहं नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्य आरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम् ध्यान वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढादशभुजां चन्द्रघण्टाय यशस्विनीं कञ्चनाभां मणिपुर स्थितां तृतीयं दुर्गा त्रिनेत्रां खड्गगदा त्रिशूल चापशंर पद्मकमण्डलुमालावराभीतकरां पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवन्दना विवाधारा कान्तकपोलां तुग्गकूचां कमनीयां लावण्यां क्षीणकटिं नितम्बनीं स्तोत्र आपदद्धद्दयी त्वमही आधाशक्तिः शुभापराम् अनिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहं चन्द्रमुखी इष्टदात्री इष्टमन्त्रस्वरूपिणीं धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहं नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनीं सौभाग्य आरोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्